अथानघाङ्ग्र्योस्तव कीर्तितीर्थयोः अन्तर्बहिस्नानविधूतपाप्मनाम् भूतेष्वनुक्रोशसुतत्वशीलिनाम् स्यात्सङ्गमोऽनुग्रह एष नस्तव। भागवतस्य चतुर्थस्कन्धे भगवान् शिवः कृपापूर्णहृदयः बद्धाञ्जलीन् राजपुत्रान् प्रचेतसः एवमाह। इयं च गीता रुद्रगीता इत्येव भागवते कथ्यते। हे अनघ परमात्मन्, तव भक्तानां संग एव अस्माकं सर्वेषां स्यात् इति सर्वैः भक्तैः भगवान् प्रार्थ्येत इति उपदिशति शिवः प्रचेतसः। अपि च सर्वान् अस्मान् साधकान्। भगवतः एते भक्तास्तु अन्तस्नानेन बहिस्नानेन च नष्टपापाः, अपि च सर्वेषु भूतेषु कृपावन्तः। अतः तेषामेव सङ्गः सर्वेषामस्माकं स्यात्। भागवतैः क्रियमाणम् अन्तस्नानं बहिस्नानं च एवं भागवते वर्णिते। भगवतः अङ्घ्र्योः पादयोः जाता तस्य कीर्तिः। तामेव कीर्तिं शास्त्रैः श्रुत्वा परांश्च उपदिश्य अन्तस्नानं कृत्वा एते भागवताः नष्टपापाः बोभूयन्ते। तस्यैव च भगवतः पादयोः उत्पन्नायां विष्णुपद्यामपि अवगाह्य बहिस्नानमपि तैः विधीयते। बहिस्नानेनापि ते नष्टपापाः। यथा अत्र भगवानेव अनघः इति संवर्ण्यते, अतः तत्प्रतिबिम्बभूताः भागवताः अपि अनघाः एव तस्य कीर्तिश्रवणेन विष्णुपदी स्नानेन च सम्पद्यन्ते। ये केचन अल्पाः ज्ञानभक्तिवैराग्यादिरहिताः अपि साधकाः तान् साधून् भागवतान् करुणाशालिनः अवलम्बन्ते, तदा ते भागवताः एतान् पामरान् नूनम् अनुगृह्णन्ति। यथा कस्मिंश्चित् संस्कृत सुभाषित साहित्य श्लोके एवं साधूनां स्वभावः सुचारुरूपेण संगृह्यते। महात्मानोऽनुगृह्णन्ति भजमानान् रिपूनपि सपत्नीः प्रापयन्त्यब्धिं सिन्धवो नगनिम्नगाः इति। भजमानान् आश्रितान् रिपूनपि शत्रूनपि महात्मानः अनुगृह्णन्ति। किमुत ये न शत्रवः परन्तु केवलं पामराः तान् नूनम् अनुगृह्णन्ति एते साधवः। सपत्नीः प्रापयन्त्यब्धिं, याः काश्चन नद्यः पर्वतात् अवरुहन्ति ताः
समुद्रगमन मार्गे याः काश्चन अन्याः सपत्न्यः विरोधिन्यः स्रवन्त्यः अल्पजलपूर्णाः अवलम्बन्ते ताः अपि स्रवन्त्यः अल्पाः एताः इति नैव तिरस्कुर्वन्ति, परन्तु ताः अपि स्वासु नदीषु संगमय्य स्वयं यदा समुद्रं गच्छन्ति तदा समुद्रे एव एताः अल्पजलपूर्णाः स्रवन्त्यः अपि समुद्रे प्रवेशयन्ति। अत्रापि गुणसमुद्रः कृपासमुद्रः भगवान् तमेव समुद्रम् अभिमुखाः धावन्ति भागवतरूपाः नद्यः। एताः अपि भागवतरूपाः नद्यः सर्वाः अल्पजलाः स्रवन्त्यः समुद्रं प्रापयन्ति। जलं तु कर्म इति सर्वैः सुज्ञातमेव वर्तते। तस्मिन्नपो मातरिश्वा दधाति इत्यादिषु। एवञ्च अप्शब्दः कर्मवाचकः। अल्पजलपूर्णाः स्रवन्त्यः इत्यस्य अर्थः अल्पकर्माचरणशक्ताः मंदाः पामराः साधकाः इति। एवञ्च अल्प ज्ञान कर्मयुक्तानपि साधकान् एते भागवताः भगवन्तं प्रति नयन्ति। अतः तेषामेव संगः अस्माकं सर्वेषां भवतु इति भवान् परमात्मा अनुगृह्णातु। यदा तेषां संगः संजायते अस्माकं पामराणां तदा भगवतः अनुग्रहोऽपि संजात इत्येव वयं चिन्तयामः। एवञ्च भागवत संगः भगवतः अनुग्रहस्य सूचकः इति सर्वैः अस्माभिः समाहित मानसैः भवितव्यम्। भागवतानां संघः एवं असदृशः वर्तते। क्षणार्धेनापि तुलये न स्वर्गं न पुनर्भवम्। भगवत्संगी संगस्य मर्त्यानां किमुताशिषः इति इयमपि प्रार्थना तेनैव हरेण उपादिश्यत प्राचेतसः प्रति। भागवतानां संगस्य क्षणार्धेनापि जायमानं यत् सुखं भवति तत्तु सुखं स्वर्गसुखस्य मोक्षसुखस्य वा सममिति नैव अहं तुलये, नैव अहं चिन्तयामि। मर्त्यानाम् आशिषः स्थन स्थान धन मानादि प्रार्थनाः आकांक्षाः किमुत? यदि स्वर्गसुखं मोक्षसुखमपि भागवत संगाज्जायमानस्य सुखं न सदृशं भवति तर्हि लौकिकसुखं भागवत संगस्य सदृशं न भवति इत्यत्र का कथा वर्णनीया? इहलोके भागवतानां संगं कृत्वा तैश्च परतत्त्वम् अधिगत्य
ये मोक्षं प्राप्नुवन्ति ते विशिष्टमेव स्वरूपसुखं प्राप्नुवन्ति। ये तु भागवतानां सङ्गम् अकृत्वा केवलं त्वरया मोक्षं प्रविशन्ति तेषां संसारनिवृत्तिस्तु भवति, परन्तु विशिष्टः आनन्दः तैः नैव लभ्यते। अतः भागवतानां सङ्गः सर्वैरपि अपेक्ष्येत इति भगवतः देवदेवस्य उमापतेः चित्ताभिमानिनः हरस्य उपदेशः भागवते प्राचेतसः प्रति कृतः। सर्वैरस्माभिरपि अनुसन्धेयः।